नमः संस्कृताय श्रीमदन्नंभट्टविरचितं तर्कसंग्रहः अथोपमानप्रकरणं मूलवाचनम् उपमानम् उपमीतिकरणमुपमानं संज्ञासंधिसम्बन्धत्वज्ञानमुपमितिः तत्करणं सादृश्यं तथा हि कश्चित् गवयपदार्थमजानन् कुतश्चिदारण्यकपुरुषात् गोसदृशो गवय इति श्रुत्वा वनं गतो गोसदृशो गवय इति वाक्यार्थं स्मरन् गोसदृशं पिण्डं पश्यति। तदनन्तरमसौ अयं गवयशब्दपदवाच्य इत्युपमितिरुत्पद्यते। अथ शब्दखण्डः शब्दप्रमाणम् आप्तवाक्यं शब्दः आप्तस्तु यथार्थवक्ता वाक्यं पदसमूहः यथा गामानयेति शक्तं पदम् अस्मात् पदादयमर्थो बोद्धव्य इतीश्वरसंकेतः शक्तिः। वाक्यार्थजाने हेतवः आकांक्षा योग्यता सन्निधिश्च वाक्यार्थजाने हेतुः पदस्य पदान्तरव्यतिरेकप्रयुक्ता न्वयाननुभावकत्वमाकांक्षा अर्थावाधयोग्यता पदानामविलम्बेनोच्चारणसन्निधिः तथा चाकांक्षा रहितं वाक्यमप्रमाणं यथा गौरश्वः पुरुषो हस्तीति न प्रमाणम् आकांक्षा विरहात् वहनिना सिञ्चतीति न प्रमाणं योग्यता विरहात् प्रहरे प्रहरे सहोच्चारितानि गामानयेत्यादि पदानि न प्रमाणं सान्निध्याभावात्। वाक्यभेदः वाक्यं द्विविधं वैदिकं लौकिकं च वैदिकमीश्वरोक्तत्वात् सर्वमेव प्रमाणं लौकिकं त्वाप्तुक्तं प्रमाणम् अन्यदप्रमाणम्। शब्दस्य करणत्वं वाक्यार्थजानं शब्दजानं तत्करणं तु शब्दः। अथावशिष्टगुणनिरूपणम् अयथार्थानुभवभेदः अयथार्थानुभवस्त्रिविधः संशय विपर्यय तर्कभेदात्। संशयः एकस्मिन् धर्मिणि विरुद्धनानाधर्मवैशिष्ट्यावगाहिज्ञानं संशयः यथा स्थाणुर्वा पुरुषो वेति। विपर्ययः मिथ्याज्ञानं विपर्ययः यथा शुक्तौ रजतम् इति। तर्कः व्याप्यारोपेण व्यापकारोपः तर्कः यथा यदि बहनिर्न स्यात् तर्हि धूमोऽपि न स्यात् इति। स्मृतिरपि द्विविधा यथार्था अयथार्था चेति। प्रमाजन्या यथार्था अप्रमाजन्या अयथार्था। सुखं सर्वेषामनुकूलवेदनीयं सुखं दुःखं सर्वेषां प्रतिकूलवेदनीयं दुःखम्। इच्छा द्वेषः प्रयत्नः इच्छा कामः क्रोधो द्वेषः कृतिः प्रयत्नः। धर्मः अधर्मः विहितकर्मजन्यो धर्मः निषिद्धकर्मजन्यस्तु धर्मः। आत्ममात्रविशेषगुणाः बुद्ध्यादयोष्टावात्ममात्रविशेषगुणाः बुद्धिच्छा प्रयत्ना नित्या अनित्याश्च नित्या ईश्वरस्य अनित्या जीवस्य। संस्कारः संस्कारस्त्रिविधो वेगो भावना स्थितिस्थापकश्चेति। वेगः पृथिव्यादि चतुष्टयमनोवृत्तिः अनुभवजन्या स्मृतिर्हेतुर्भावना आत्ममात्रवृत्तिः अन्यथा कृतस्य पुनस्तदवस्थापादकः स्थितिस्थापकः कटादि पृथिवीवृत्तिः। कर्मलक्षणं चलनात्मकं कर्म ऊर्ध्वदेशसंयोगहेतुरुत्क्षेपणम् अधोदेशसंयोगहेतुरपक्षेपणम्। शरीरस्य सन्निकृष्टसंयोगहेतुराकुञ्चनं विप्रकृष्टसंयोगहेतुः प्रसारणम् अन्यत् सर्वं गमनम्। सामान्यलक्षणं नित्यमेकमनेकानुगतं सामान्यं द्रव्यगुणकर्मवृत्ति तद्विविधं परापरभेदात्
परं सत्ता अपरं द्रव्यत्वादि विशेषलक्षणं नित्यद्रव्यवृत्तयो व्यावर्तकाः विशेषाः समवायलक्षणं नित्यसम्बन्धः समवायः अयुतसिद्धवृत्तिः ययोर्द्वयोर्मध्ये एकमविनश्यदपराश्रितमेवावतिष्ठते तावयुतसिद्धौ यथा अवयवावयविनौ गुणगुणिनौ क्रियाक्रियावन्तौ जातिव्यक्ति विशेषनित्यद्रव्ये चेति अभावलक्षणं प्रागभावः अनादिः शान्तः प्रागभावः उत्पत्तेः पूर्वं कार्यस्य प्रध्वंसाभावः सादीरनन्तः प्रध्वंसः उत्पत्त्यनन्तरं कार्यस्य अत्यन्ताभावः त्रैकालिकसंसर्गावच्छिन्नप्रतियोगिताकोऽत्यन्ताभावः यथा भूतले घटो नास्ति अन्योन्याभावः तादात्म्यसम्बन्धावच्छिन्नप्रतियोगिताकोऽन्योन्याभावः यथा घटः पटो नेति पदार्थनिष्कर्षः सर्वेषां पदार्थानां यथा यथमुक्ते स्वन्तर्भावात् सप्तैव पदार्था इति सिद्धम् काणादन्यायमतयोर्बालव्युत्पत्तिसिद्धये अन्नं भट्टेन विदुषा रचितस्तर्कसङ्ग्रहः। धन्यवादाः।